भाष्यञ्जार्थविस्तरम् अनन्तोऽर्थप्रकटितस्त्वयानो भाष्यसङ्ग्रहे यथावद्यादिक्यादुर्भाष्यानुभाष्ये विधाय संक्षेपभाष्यमपि इति स्वध्यायति दुष्टं योक्तगुणविदिष्टेट देवता गुणति पूर्वं चिकीर्षितं मृदिदानीते ओं नारायणमिति नारायणं गुणैः सर्वैरुदीर्णं दोषवर्जितम् एवं गम्यं गुरुंश्चापि नत्वा सूत्रार्थ उच्यते विष्णुरेव विजिज्ञास्यः सर्वकर्ता कमोदितः अन्वयादीक्षतेश्च पूर्णानन्दोऽन्तरक्तवदो प्रणेता ज्योतिरित्याद्यै प्रसिद्ध्यैरन्यवस्तुषु उच्यते विष्णुरेवैकः सर्वैः सर्वगुणत्वदः सर्वगोत्ता नियन्ता च दृश्यत्वायुग्नितः सदा स्वरीवान्तरत्वादि लिङ्गैः सर्वैयुतस्य हि सर्वाश्रयः पूर्णगुणः सोऽक्षरः सन्नुतब्जगः सूर्यादिपादकप्राणप्रेरको दैवतैरपि तेजो न वेद्यै शूद्राद्यै कम्पकोऽन्यश्च जीवतः पतित्वादिगुणैर्युक्तस्तदन्यद्रजवाचकैः मुख्यतः सर्वशब्दैश्च वाच्य एको जनार्दनः अव्यक्तकर्मवाचीश्च वाच्य एकोमिदात्मकः अवान्तरम् कारणम् च प्रकृतिः शून्यमेव च इत्यादिन्यत्र नियतैरपि मुख्यतयो निजः शब्दैरतोऽनन्तगुणो यश्शब्दायोगवृत्रयः स्मृतिविरुद्धत्वान् हृदयो न गुणान् हरे देवतावचनादापो वदन्ति इत्यादिकं वचः युक्तवाद्यसन्नैवाकारणम् दृश्यते क्वचित् जीवप्रदानादिशब्दा ब्रह्मैव नापरम् वदन्ति कारणत्वेन क्वापि पूर्णगुणो हरिः स्वातन्त्र्यात् सर्वकर्तृत्वानायुक्तं तद्वदेत् श्रुतिः भ्रान्तिमूलतया सर्वसमया नाम युक्तितः तद्विरोधात् वचनं वैदिकं शृङ्ग्यतां रुचे आकाशादिसमस्तम् च तज्जम् तेनैव लीयते सोऽनुत्पत्तिलयकर्ता जीवस्तद्वजगः सदा भासो हरिः सर्वरूपेष्वपि समः सदा मुख्यप्राणश्चेन्द्रियाणि देहश्चैव तदुद्भवः प्राणवशे सर्वम् स विष्णोर्वशगः सदा दोषोर्जितस्तस्मात् भगवान् पुरुषोत्तमः गुणाश्च विरुद्धास्तस्य वेदेन सर्वशः येन कर्मणा स्वर्गं निरयं च विकर्मणा ज्ञानेन ततमो ज्ञानेनैव परम् पदम् तस्मात् विरक्तः सन् ज्ञानमेव तमाश्रये सर्वावस्था प्रेरकश्च सर्वरूपेष्वभेदवान् सर्वदेदेषु कालेषु स एकः परमेश्वरः भक्तितारतम्येन तारतम्यम् विमुक्तिकम् चिदानन्द आत्मेति मानुषैस्तु सुरेश्वरैः यथा क्रमम् बहुगुणैर्ब्रह्मणा त्वखिलैर्गुणैः स्याः सर्ववेदैश्च सर्वैरपि यथा बलम् ज्ञेयो विष्णुर्विशेषस्तु ज्ञाने स्यादुत्तरोत्तरम् सर्वेऽपि पुरुषार्थाः सुज्ञानादेव न संशयः लिप्यते ज्ञानवांश्च सर्वदोषैरपि क्वचित् न दोषेतु कस्यापि वृद्धिः ह्रासो विमुक्तिको गुणाम् सुराणाम् मुक्तवतो सुखम् क्लुप्तम् यथा क्रमम् विष्णुर्ब्रह्म ददातेत्येवम् नित्यमुपासनम् कार्यमापद्यते ब्रह्मा तेन यान्त्यपरोक्षता प्रारब्धकर्मणोऽन्यस्य ज्ञानादेव परीक्षयः अनिष्टस्य भयस्यापि सर्वस्यान्यस्य भोगतः उत्तरेषुत्तरेष्वैवम् यावद्वायम् विमुक्तिका प्रविश्य भुञ्जते भोगाम् सदन्तर्बहिरेव वा आयुर्विष्णुम् प्रविश्चैव भोगांश्चैवोत्तरोत्तरम् क्रम्यमानुषा मुक्तिम् यान्ति देहक्षयात् सुरा अर्चिरादिपदा वायुम् प्राप्यते न जनार्दनम् यान्तुद्यमो नरो जाद्या ब्रह्मलोकात् सह मुना यथा दङ्कल्पभोगांश्चादिनानन्दशरीरिणः जगत्सृष्ट्यादिविषये महासामर्थ्यमप्यते तिरक्तिमन्त्रस्य विना स्वाभाविकोत्तमा अनन्यवशगाश्चैव
स्वारद्धिर्ह्रासविवर्जिता काजरहिता नित्यम् मोदन्ते विरतम् सुखम् पूर्णप्रज्ञेन मुनिना सर्वशास्त्रार्थसङ्ग्रहः अयम् प्रीयताम् तेन परमात्मा रवावतिः नमो नमो शेषदोषदूरपूर्णगुणात्मने सर्वपूर्वेद्य वन्द्याय श्रीवराजते नारायणाय परिपूर्णगुणार्णवाय विश्वोदयस्थितिलयो नियतिप्रदाय प्रदाय विबुधा सुरदुःख्यदुःखसत्कारणाय विददाय नमो नमस्ते यो विप्रलम्ब विपरीतमतिप्रभूतान् वादान् निरस्य कृतवान् भुवि तत्त्ववादम् सर्वेश्वरो हरिरिति प्रतिपादयन्तमानन्दतीर्थमुनिवर्यमहम् नमामि ब्रह्मान्ताग्रवः साक्षादिष्टम् दैवम् श्रियःपतिः आचार्याः श्रीमदाचार्या सन्तु मे जन्मजन्मनि पूर्णप्रज्ञकृतम् भाष्यम् आदौ तद्भावपूर्वकम् यो व्याकरोन्नमस्तस्मै पद्मनाभाख्ययोगिने सीतामूलरामार्चा कोशे गजपते स्थिता वेदानीदा नमस्तस्मै श्रीमन्हरिभिक्षवे साधिताखिल सत्त्वम् बाधिता किल दुर्मतम् बोधिता किल सन्मार्गम् माधवाख्येतिम् भजे यो विद्यारण्यविपिनम् तत्त्वमस्य सिनाच्छिनद दक्षोऽभ्यतीर्थाय नमस्तस्मै महात्मने यस्य वाक्कामधेनुर्नः कामितार्तान् प्रयच्छति सेवेदम् जययोगीन्द्रम् कामबाणच्छिदम् सदा आद्यतद्वैतन्ध्यकारप्रद्योतनमहर्निशम् विद्यादिराजम् सुगुरम् हृद्यामिदगुरुम् भजे ीन्द्रारूढपदासक्तम् राजेन्द्रमुनिसेवितम् श्रीकवीन्द्रमुनिम् वन्दे भजताम् चन्द्रसन्निभम् वासुदेवपदद्वन्द्ववारिदासक्तमानसम् पदव्याख्यानकुशलम् वागीतयतिमाश्रये जगन्नविजनाब्देन्दो रामौ व्यासपदार्चकः रामचन्द्रगुरुपूजात् कामितार्थप्रदायकः केरलम् तथा सेतुमागम् गञ्चा हिमालयम् निराकृताद्वैतश्रीवम् विभुतेन्द्रगुरुम् भजे सप्तरात्रम् कृष्णवेण्यामुषित्वा पुनरुत्थितम् पितामित्रगुरुम् वन्दे विभुतेन्द्रकरोद्भवम् परैरप्रहृता मूलरामार्चा गुरुवनुग्रह वेदानीता नमस्तस्मै रघुनन्दनविक्षवे चकारोपवासेन त्रिवारम् भूप्रदक्षिणम् तस्मै नमो यतीन्द्राय श्रीसुरेन्द्रतपस्विने भक्तानाम् मानसाम् भोजभानवे कामधेनवे मदाम् कल्पतरवे जयीन्द्रगुरवे नमः कुशाग्रमतजे भानुद्युजये वादिभीतजे आराधितश्रीपदये सुधीन्द्रयदये नमः गुरुवादिध्वान्तर्वये वैष्णवेन्दीवरेन्दवे श्रीराघवेन्द्रगुरवे नमोऽत्यन्तदयालवे सान्द्रबोधाय शास्त्रेषु निस्तन्द्रमनसे हरो राघवेन्द्रकुमाराय नमो योगीन्द्रयोगिने राघवेन्द्रार्पितधुजे योगेन्द्रार्पितसूनवे श्रीमत्सूरीन्द्रयदये सुतपोनिधये नमः पूर्णप्रज्ञमताम् बोधिपूर्णेन्दुमकलम् किनम् जनाम्बुदिवास्वन्तम् सुमतीन्द्रगुरुम् भजे पारसामृताम् बोधिमपारमहिमान्वितम् उपास्महे तवो मूर्तिमुपेन्द्रगुरुपुङ्गवम् मन्दारुजनसन्दोहमन्दारुतरुसन्निभम् वृन्दारकगुरुप्रख्यम् वन्दे वादीन्द्रदेजिकम् वसुधातलविख्यातम् वैराग्यादिगुणार्णवम् वेदवेदाङ्गचतुरम् वसुदेन्द्रगुरुम् भजे वादे विजयशीलाय वरदाय वरार्थिना वदान्यजनसिंहाय वरदेन्द्राय ते नमः धरणे मण्डले ख्यातम् धैर्यादिगुणबृंहितम् धिकृता अशेजवादीवम् धीरसिंहगुरुम् भजे भूदेववन्द्यवाजाब्दम् भूतिमन्तमभीष्टदम् भूतले साधुविख्यातम् भुवनेन्द्रगुरुम् भजे सेवासमुद्भूतसुखसंवित्समाश्रयम् जनाभीष्टदातारम् सुबोधेन्द्रगुरुम् भजे सुयत्तिजालसहितम् सुजनामोदकारिणम् सुरोत्तमगुरुप्रख्यम् सुजनेन्द्रगुरुम् भजे सुधासारार्थतत्त्वज्ञम् सुरद्रुमसमम् सदा आदिपगुरुप्रख्यम् सुज्ञानेन्द्रगुरुम् भजे सुधांशुमिव सम्भूतम् सुज्ञानेन्द्रसुधाम्बुधौ उदीतम् दोहदम् सेम्यम् सुधर्मेन्द्रगुरुम् भजे धर्मेन्द्रकराब्जोत्थम् सुविद्वन्मणिराजितम् पृष्टान्नप्रदातारम् सुगुणेन्द्रगुरुम् भजे जिज्ञासया सर्वसुपुदानन्ददायका प्रज्ञेन्द्रमुनिम् वन्दे सदा विद्यागुरुन्मम सुविद्वक्तमलोल्लासमार्ताण्डम् सुगुणाकरम् शास्त्रासक्तहृदयम् सुकृतीन्द्रगुरुम् भजे
कार्यमलसद्बोधम् सुकीर्तिविलसद्विषम् संस्तुत्य गुणम् सुशीलेन्द्रगुरुम् भजे सुशीलेन्द्रकराब्जोत्थम् सुशान्त्यादिगुणार्णवम् प्रवचनासक्तम् सुव्रतीन्द्रगुरुम् भजे सुखतीर्थमताद्वेन्दुम् सुधीन्द्रसुतसेवकम् परिमलासक्तम् सुयमीन्द्रगुरुम् भजे यमीन्द्रकराब्जोत्थम् सुविद्याबोधकम् सदा मूलरामपूजाढ्यम् सुजयीन्द्रगुरुम् भजे सुधीतनसुमन्दारम् सुधीन्द्रसुतसुप्रियम् शमीन्द्रगुरुम् वन्दे सुजयीन्द्रकरोद्भवम् सुषमीन्द्रकराब्जोत्थम् राघवेन्द्रगुरुप्रियम् यतीन्द्रगुरुम् वन्दे मूलरामार्चने रतम् श्रीसुरेन्द्रगुरोर्पादपद्मे रागस्य पीडना रत्नेन गतलोपेते सेवे दृश्यानि सेविते अस्मद्गुरुचरणानाम् चरणाभरणाम् बुरुह प्रणिमम् शरणम् कलये सकलश्रेयो निलयो निरन्तरन्नाः तेभ्यो माता मधो मत्पिन्वाते पयः पीयो सन्द्योरदेतिरद्रे बर्हा उक्तदुष्मान् ऋजवरान् स्वप्नादस्ताङ्गादित्या अनुमता स्वस्तये देवापित्रे विश्वदेवाय वृष्णे यज्ञैर्विधेव नमसा हविर्भिः बृहस्पते दुप्रजा वीरवन्तो भयग्स्यामपतयोरजीना श्रीगुरुभ्यो नमः हरिः ओम् संयोरावृणीमहे गातुम् यज्ञाय गातुम् यज्ञपदये देवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजम् नो अस्तु द्विपदे चतुष्पदे ॐ शान्तिः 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 सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् भूमिम् विश्वतो ऋत्वा अत्यतिष्ठद्दजाङ्गुलम् पुरुष ये वेदगुम् सर्वम् भूतम् यच्च भव्यम् उदामृतत्वस्येषा नः तन्नेनाधिरोहति एतावानस्य महिमा ततोऽध्यायागश्च पूरुजः पादोऽस्य विश्वाभूतानि पादस्यामृतम् दिवि त्रिपादोर्ध्वबुधैत्पुरुषः पादोऽस्येहा भवात् पुनः ततो विश्वम् व्यक्रामत् शासनानशने अभि तस्माद्विराडजायत विराजो अधिपूरुजः जातो अत्यरिच्यत पश्चाद्भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्यासीदाज्यम् ग्रीष्म युग्मः शरद्धविः सप्तास्यासन् परिधयः सप्त समिदकृता देवायद्यज्ञम् तन्वाना भग्नन् पुरुषम् पशुम् तैयज्ञम् बर्हिषि प्रोक्षन् पुरुषम् जातमग्रतः तेन देवा अयजन्त आध्या ऋषयश्च ये तस्माद्यज्ञात् सर्वहुतः संवृतम् ऋजदाज्ञम् पशोगस्तागश्चक्रे वायव्यान् अरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः ऋजः सामानि जग्निरे सन्नागुंसि जग्निरे तस्मात् यतुस्तस्मादजायता तस्मादश्वा अजायन्त एकेचो भजादतः गावोह जग्निरे तस्मात् तस्माज्जाता अजापयः यत्पुरुषम् ह्यददुः गीताम् व्यकल्पयन् मुखम् किमस्य गौ बाहू बाहुरोपादावुच्छेदे ब्रह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः तदस्य यद्वैष्यः भ्यागुम् शूद्रो अजायता चन्द्रमा मनसो जातः चक्षो सूर्यो अजायता मुखादिन्द्रश्चाग्निश्च प्राणात् वायुरजायता ताभ्या आसीदन्तरिक्षम् ईष्णोऽप्यौ समवर्तता पद्भ्याम्बो मृदिश श्रोत्रात् तथा लोकागुम्बकल्पयन्
आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताद्यमुदा जहार क्रप्रविद्वान् व्रतिजश्च तस्रः तमेवं विद्वानमृत इह भवति नान्यपन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवा तानि धर्माणि प्रथमान्यासन् देहनागं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः अध्रः सम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्ततादि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत इह भवति नान्यपन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्तैवं ब्राह्मणो विद्यात् अस्य देवा असन्वजे ईश्चते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याक्तम् इष्टं मनिषाणा मनिजाना सर्वं मनिषाणा क्षय्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपदये देवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् छन्नो अस्तु द्विपदे चतुष्पदे ॐ शान्ति शान्ति शान्तिः ॐ केशवाय नमः ॐ नारायणाय नमः ॐ माधवाय नमः ॐ गोविन्दाय नमः ॐ विष्णवे नमः ॐ मधुसूदनाय नमः ॐ त्रिविक्रमाय नमः ॐ वामनाय नमः ॐ श्रीधराय नमः ॐ ऋषिकेशाय नमः ॐ पद्मनाभाय नमः ॐ दामोदराय नमः ॐ सङ्कर्षणाय नमः ॐ वासुदेवाय नमः ॐ प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ पुरुषोत्तमाय नमः ॐ दोक्षजाय नमः ॐ नारसिंहाय नमः ॐ अच्युताय नमः ॐ जनार्दनाय नमः ॐ उपेन्द्राय नमः ॐ हरये नमः ॐ श्रीकृष्णाय नमः ॐ मत्स्याय नमः ॐ कूर्माय नमः ॐ वराहाय नमः ॐ नारसिंहाय नमः ॐ वामनाय नमः ॐ भार्गवाय नमः ॐ रामाय नमः ॐ कृष्णाय नमः ॐ बुद्धाय नमः ॐ कल्कने नमः ॐ विश्वाय नमः ॐ विष्णवे नमः ॐ षट्काराय नमः ॐ भूतभयोद्रववे नमः ॐ भूतकृते नमः ॐ भूतकृते नमः ॐ भावाय नमः ॐ भूतात्मने नमः ॐ भूतभावनाय नमः ॐ भूतात्मने नमः ॐ परमात्मने नमः ॐ मुक्तानां परमाकृतये नमः ॐ अव्ययाय नमः ॐ पुरुषाय नमः ॐ साक्षिणे नमः ॐ क्षेत्रज्ञाय नमः ॐ अक्षराय नमः ॐ योगाय नमः ॐ योगविदां नेत्रे नमः ॐ प्रधानपुरुषेश्वराय नमः ॐ नारसिंहोपजे नमः ॐ श्रीमते नमः ॐ केशवाय नमः ॐ पुरुषोत्तमाय नमः ॐ गुरुस्मै नमः ॐ सर्वाय नमः ॐ शर्वाय नमः ॐ शिवाय नमः ॐ स्थाणवे नमः ॐ भूतादये नमः ॐ अव्याय निधये नमः ॐ सम्भवाय नमः ॐ भावनाय नमः ॐ भर्त्रे नमः ॐ नभर्त्रे नमः ॐ प्रभवाय नमः ॐ प्रभवे नमः ॐ ईश्वराय नमः ॐ स्वयंभुवे नमः ॐ शम्भवे नमः ॐ आदित्याय नमः ॐ पुष्कराक्षाय नमः ॐ महास्वनाय नमः ॐ अनादलिधराय नमः ॐ दात्रे नमः ॐ विधात्रे नमः ॐ दातृत्तमाय नमः ॐ प्रमेयाय नमः ॐ ऋषिकेशाय नमः ॐ पद्मनाभाय नमः ॐ वरप्रभवे नमः ॐ विश्वकर्मणे नमः ॐ मनवे नमः ॐ त्वष्ट्रे नमः ॐ नविष्टाय नमः ॐ गौराय ध्रुवाय नमः ॐ अग्राख्याय नमः ॐ शाश्वताय नमः ॐ कृष्णाय नमः ॐ लोहिताक्षाय नमः ॐ मृतर्दनाय नमः ॐ प्रभूताय नमः ॐ त्रिगुरुधाम्ने नमः ॐ पवित्राय नमः ॐ
मंगलाय परस्मै नमः ॐ ईशानाय नमः ॐ प्राणदाय नमः ॐ प्राणाय नमः ॐ ज्येष्ठाय नमः ॐ ज्येष्ठाय नमः ॐ प्रजापतये नमः ॐ हिरण्यगर्भाय नमः ॐ भूगर्भाय नमः ॐ माधवाय नमः ॐ मधुसूदनाय नमः ॐ ईश्वराय नमः ॐ विक्रमिणे नमः ॐ नन्विने नमः ॐ मेधाविने नमः ॐ विक्रमाय नमः ॐ क्रमाय नमः ॐ नत्तमाय नमः ॐ राधर्षाय नमः ॐ दग्नाय नमः ॐ ऋतये नमः ॐ आत्मवदे नमः ॐ दुरेजाय नमः ॐ जरणाय नमः ॐ जर्मणे नमः ॐ विश्वरेतसे नमः ॐ प्रजापवाय नमः ॐ मन्ये नमः ॐ संवत्सराय नमः ॐ व्याळाय नमः ॐ वर्धयाय नमः ॐ सर्वदर्शनाय नमः ॐ अजाय नमः ॐ सर्वेश्वराय नमः ॐ सिद्धाय नमः ॐ सिद्धये नमः ॐ सर्वादिये नमः ॐ अच्युताय नमः ॐ वृषाकवये नमः ॐ आत्मने नमः ॐ सर्वयोगविनिस्पृताय नमः ॐ वसवे नमः ॐ वसुमनसे नमः ॐ सत्याय नमः ॐ समात्मने नमः ॐ असंहिताय नमः ॐ समाय नमः ॐ मोगाय नमः ॐ पुण्डरीकाक्षाय नमः ॐ वृषकर्मणे नमः ॐ वृषाकृतये नमः ॐ रुद्राय नमः ॐ भूजरसे नमः ॐ अभ्रवे नमः ॐ शौनये नमः ॐ दृश्यवते नमः ॐ वृताय नमः ॐ शाश्वतस्थानवे नमः ॐ वरारोहाय नमः ॐ महाधुपते नमः ॐ सर्वगाय नमः ॐ विद्भारवे नमः ॐ शुक्सेनाय नमः ॐ जनार्दनाय नमः ॐ वेदाय नमः ॐ वेदविदे नमः ॐ विङ्गाय नमः ॐ वेदाङ्गाय नमः ॐ वेदविदे नमः ॐ कवये नमः ॐ लोकाध्यक्षाय नमः ॐ दुराध्यक्षाय नमः ॐ धर्माध्यक्षाय नमः ॐ कृताकृताय नमः ॐ चतुरात्मने नमः ॐ चतुर्व्यूहाय नमः ॐ चतुर्दंष्टाय नमः ॐ चतुर्भुजाय नमः ॐ राजष्णवे नमः ॐ भोजनाय नमः ॐ भोक्ते नमः ॐ वैष्णवे नमः ॐ जगराजनाय नमः ॐ अनघाय नमः ॐ विजयाय नमः ॐ जेत्रे नमः ॐ शोणये नमः ॐ पुनर्वसवे नमः ॐ वेन्द्राय नमः ॐ वामनाय नमः ॐ प्रांशवे नमः ॐ मोगाय नमः ॐ मृदाङ्गवाणये नमः ॐ अक्षोभ्याय नमः ॐ सर्वप्रहरणायुधाय नमः ॐ सर्वप्रहरणायुधाय नमः ॐ नमः इति श्रीपतिरप्रदिरनिकेशादिभवादे करुणापूर्णवरप्रदचरितं ज्ञापयमेते सुरवन्द्यादिपसत्वरवनिताशेषगुणानम् करुणापूर्णवरप्रदचरितम् ज्ञापयमेते सकलध्वान्तविनाशन परमानन्दसुधाहो करुणापूर्णवरप्रदचरितम् ज्ञापयमेते त्रिजगत्पोतसदार्चितचरणाशापतिधातो करुणापूर्णवरप्रदचरितम् ज्ञापयमेते त्रिगुणातीतविदारकभरितो देहि सुभातिम् करुणापूर्णवरप्रदचरितम् ज्ञापयमेते शरणं कारणभावन भवमेतात सदालम् करुणापूर्णवरप्रदचरितम् ज्ञापयमेते मरणप्राणदपालक जगदीशावसुभक्तिम् करुणापूर्णवरप्रदचरितम् ज्ञापयमेते तरुणादित्य
नित्य सवर्णकचरणाब्जामलके वेदपूरान् विश्वा आयो देवानां नामदा विश्वदश्चक्रुद विश्वदो मुगो विश्वदो बाहृद विश्वदस्वा संदृष्टं दनामभयं समाकृतमस्वम्यं दत्तां वरुणश्च मन्यो तासामावरवोच्छुरस्वैवानमुकाम्बुजः श्रीरामभद्रस्सग्रे साक्षात् मन्मथमन्मथः सर्वगुणसम्पूर्णः सर्वदोषविवर्जितः प्रीतये बालं विष्णुरमे परमस्पृहतो यश्चन्दतां वृषभो विश्वरूपः भ्योऽद्यमृतात् सम्भवोव समेन्द्रो मेधया स्पृणोतु अमृतस्य देवधारणो भूयासं शरीरं मे विचर्षणम् जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरिविश्रुवम् ब्रह्मणः कोशोऽसि मेधया पिहितः इदं मे गोपाय आवहन्ति वितन्वाना कुर्वाणाजीरमात्मनः वासागुंसि मम गावश्च अन्नपाने च सर्वदा मे श्रियमावह ओमशां पशुभिः सह स्वाहा आमायन्त ब्रह्मचारिणः स्वाहा विमायन्तु ब्रह्मचारिणः स्वाहा रमायन्त ब्रह्मचारिणः स्वाहा रमायन्तु ब्रह्मचारिणः स्वाहा रमायन्त ब्रह्मचारिणः स्वाहा रोचनेदानि स्वाहा श्रेयान्वस्य सोऽसानि स्वाहा समाभगप्रविश स्वाहा निभगाहं त्वयि मृजे स्वाहा यथा मास अहर्जरम् धातरायन्त सर्वतः स्वाहा फलिता तत्त्वपोषेदायदर्शतम् देवस्य वर्गः सहासो यतो
पितरशतं देवस्य वर्गः सहासो यतो जनि यदेमुपह्वराते साधाते मतिर्ऋतस्य धेना अनयन्त सस्रुताः రామచంద్రదేవుడికి కనకాభిషేకం జరుగుతుంది. ప్రార్థన చేసుకోవాలండి. రామాయ రామభద్రాయ రామచంద్రాయ శ్రీ రఘునాథాయ నాథాయ శ్రీరాయ అవదే నమః. దుర్వాదిద్వాన్ దర్వే విష్ణవేంద్ర వృందవే శ్రీ రాఘవేంద్ర గురువే నమో దయాలవే అద్యపురోచర దేవుడు జయృష్టాయాం శుభతితో శ్రీమద్వాదీంద్ర రాఘవేంద్ర తీర్థకుందరత భారతీ గుణాంతర్గత సీతావతి శ్రీమన్మూల రామచంద్ర ప్రణయ సీతావతి శ్రీమన్మూల రామచంద్ర ప్రీతృతం ద్రవగుణీ నక్షత్రే కన్యారాసు జాతానాం శ్రీమత్సుదేంద్ర శ్రీపాదానాం దర్శనాం శ్రీవర్ణం క్షమిస్త్రిముజాచోనాం తుమస్యాగ్ర్యాత్రమస్య పశూద్రస్యాజ్ఞాచనాం శ్రీచాచానాం దిస్యాదేశాం సర్వేషాం సకుటుంబానాం సపరివారాణాం క్షేమస్థైర్మనేష సుదేవార్ధృణాం ధర్మార్థగామి మోక్ష చతుర్విధ పరపురుషార్థ సిద్ధార్థం శ్రీమన్మూలరామచంద్ర స్వామినః ಕನಕಾಭಿಷೇಕಂ ಗುರುಮುಖೇನ ಕಾರಯಿಷ್ಯೆ. ಕನಕಾಭಿಷೇಕ ಆಗ್ತಾ ಇದೆ, ಎಲ್ಲರೂ ಪ್ರಾರ್ಥನಾ ಮಾಡ್ಕೊಳ್ಳಿ. ಕನಕಾಭಿಷೇಕಂ ನಡಿಕೆಬಹುದು, ಪ್ರಾರ್ಥನಾ ಪಣ್ಣಿಕೋಂಗ. ಓಂ ದೇವಸ್ಯತ್ವಾದ ವಿದು ಪ್ರಸವೇ ಊಷ್ಣೋ ಹಸ್ತಾಭ್ಯಾಂ ತೇಜಸೇ ಬ್ರಹ್ಮವತ್ಯದಾಯ ವಿಚಿಂಚಾಮಿ ಅಶ್ವಿನೋರ್ಬಾಹುಭ್ಯಾಂ ಸರಸ್ವತ್ಯೇ ವೈರಜ್ಯೇನ ವೀರ್ಯಾಯಾಧ್ಯಾತ್ಮ್ಯಾಯ ದೇವಸ್ಯತ್ವಾದ ವಿದು ಪ್ರಸವೇ ध्याय विषिञ्जामि देवस्यत्वादविदु अश्विनोर्बाहुभ्याम् इन्द्रस्येन्द्रियेण वाजिनं सोमगुं राजानं वरुणमग्निमन्वारभामहे देवस्यत्वादविदु प्रसवे अश्विनोर्बाहुभ्याम् ऊष्णो हस्ताभ्याम् भूर्भुवस्सुवः बभुक्पितुमान् नित्य आशाये द्वितीयमा सप्तजीवादुमातृषु तृतीयामस्य वृषभस्य दोहसे दश प्रमतिं जनयन्त योषाणः यदि बुद्धान्मा इजस्य वर्पादयीदानादस्रवासा గ్రంథాసూరయాః. ప్రార్థన ಮಾಡ್ಕೊಳ್ಳಿ. ప్రార్థనం చేసుకోవాలండి. ప్రార్థనం పణ్ణికోంగా. పితుప్పారమాన్ నీయతే పర్యామృక్షుతో వీరదోదం దూరోహదే ఉభాయదస్య జనుషం యదిన్వాత ఆదిత్య విష్ణో అపవద్ఘృణాశుచేః ఆజిన్మాతృరావే సత్యాస్వాజుదిరహం సమానవరుపియ వివావృధే పూర్వారోహత్సనాజువో నినవ్యాసీష్వవారాసుధావతేవో యస్తే మన్యో వీధత్వజ్రదాయ గదః భోజ పుష్యతి విశ్వామానుషగు సాఖ్యామదా సమార్జన్వయాయుజా సహస్కృతేన సహసా సహస్వతా మన్యురింద్రో మన్యురేవాసా దేవో మన్యురహో దావరుణో జాతవేదా విషాయిలతే మానోషీర్యా పాహినో మన్యో తపసా సజోషాః వీహి మన్యో తపసస్తవీయాन्तపాదాయుజా విజాహి శత్రూన్ అమిత్రః వృత్రః దస్యుః చ విశ్వావసోన్యాభారత్వం నః మన్హిమన్యో అభిభూత్యోజా స్వయంభూర్ భామో అభిమాదిజాః విశ్వచర్షణిః సహోరిః సహ వానస్మాన్ స్వోజప్రదానాసుధేః అభాగः సన్నపపరే ఏదో అస్మిత వక్రత్వా తవిదస్య ప్రజేదః మన్యో క్రతుర్జేః లాహం స్వాతనోర్పాలతేజాయమేః యంతే అస్యుపమే కిర్వాం
प्रातीचीनः साहुरे विश्वदायः वज्रन्नभिमामावृत्स्वहना वदस्योऽमृतभोज्यापे अभिप्रेहि दक्षिणतो भावामेदा वृत्राणि जङ्गना बभूरि जुहोमि ते धरुणम् मध्वो अग्रामुभावो मन्यो सरतामारुजन्दो हर्षामाणादो ऋषितामारुत्वः अभिप्रयन्तु नरो अग्निरूपा अग्निरीव मन्यो द्विजिदः साहस्वदेनानीर्णः सहुरे पूतयेति शत्रून् विभाजस्व वेदवोचो मिमानो विमृतोः नुदस्व सहस्वमन्यो अभिमादिमस्मै ऋचन् वृणन् प्रावृणन् ब्रेहि दत्रून् देवाजो नन्वारो रुद्रे वशीवशम् यस एकजत्वम् एको बभूनामासि मन्यपीडितो विषम् विषम् युधयेदम् देजादि रुक्तरुक्त्वया युजा वयम् युमन्तम् घोषम् विजयाया गृह्महे वेदगृचिन्द्रायुवानवप्रभो ओस्माकम् मन्यो अधिपाभावेह नामासहुरे गृणीमसि विद्मातमुत्संयता बभूत आभूत्यादहजा वज्रदाय कदहो विवरज विभूतवुत्तारम् कृत्वा नो मन्यो सह मेध्येति महाधनस्य पुरुहूत संसृजे तम् दृष्टम् तनामुपयम् समाकृतमस्मभ्यम् दत्ताम् वरुणश्च मन्युः धियम् ददाना हृदयेषु शत्रावः पराजितासो अपनिलायन्ता दूरमस्मच्छत्रभो इन्दुपीताः राज्ञे कृणुताम् तद्विशाखे नो देवा अनुमदन्तु यज्ञम् पश्चात् पुरस्तादभयन्नो अस्तु दन्ति यच्चादूरके भजम् विन्दति मामिह मानविदज्जाहि तत्पायामि अहेडमानो वरुणेह बोध्यर्षकम् समान आयुप्रमोषे नो वुनक्तो तेजस्विनावधीतमस्तु मा विद्विषावहे तदेशाभ्युक्ता निहितम् गुहायाम् परमे व्योमन् ब्रह्मणा विपश्चिदेति आकाशाद्वायुः योरग्निः अग्नेरापः पृथिवी पृथिव्यावोषधयः ओषधीभ्योऽन्नम् अन्नात् पुरुषः तपायेदपुरुषोन्नरसमयः येदमेव शिरः अयम् दक्षिणः पक्षः अयमुत्तरः पक्षः अयमात्मा इदम् पुच्छम् प्रतिष्ठा तदप्येजश्लोको भवति अन्नाद्वै प्रजाः प्रजायन्ते याकाश्च पृथिवीगश्रिताः अन्नेनैव जीवन्ते अथैनदपि यन्यन्ततः गुंहि भूतानाम् ज्येष्ठम् तस्मात् सर्वौषधमुच्यते सर्वम् वैदेन्नमाप्नुवन्ति येन्नम् ब्रह्मोपासते अन्नगुंहि भूतानाम् ज्येष्ठम् तस्मात् सर्वौषधमुच्यते अन्नाद्भूतानि जायन्ते
जायन्ते जातान्यन्येन वर्धन्ते अद्यतेत्य च भूतानि तस्मादन्नं दरुच्यत इति तस्माद्वाये तस्मादन्नरसमया अन्योऽन्तर आत्मा प्राणमयः तेनैष पूर्णः सवायेज पुरुषविधये वा तस्य पुरुषविधता अन्वयम् पुरुषविदः तस्य प्राण एव शिरः यानो दक्षिणपक्षः अपानवुत्तरः पक्षः आकाश आत्मा पृथिवीपुच्छम् प्रतिष्ठा तदप्येजश्लोको भवति प्राणम् देवा अनुप्राणन्ते दृश्या पशवश्च ये प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यते सर्वमेव आयुर्यन्ते ये प्राणम् ब्रह्मोपासते प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यत इति तस्यैष एव शारीर आत्मा यः पूर्वस्या तस्माद्वाये तस्मात् प्राणमया अन्योऽन्तर आत्मा मनोमयः तेनैष पूर्णः सवायेज पुरुषविधये वा तस्य पुरुषविधता अन्वयम् पुरुषविदः तस्य यजुरेव शिरः दक्षिणपक्षः वामोत्तरः पक्षः आदेश आत्मा सर्वाङ्गिरसः पुच्छम् प्रतिष्ठा तप्येजश्लोको भवति यतो वाचो निवर्तन्ते प्राप्यमनसादः आनन्दम् ब्रह्मणो विद्वान् निवेदि कदा जनेति तस्यैष एव शारीर आत्मा यः पूर्वस्य ಶ್ರೀ ಬ್ರಹ್ಮದೇವರ ಕರಾರ್ಚಿತ ಶ್ರೀಮನ್ ಮೂಲರಾಮಚಂದ್ರದೇವರು ಶ್ರೀ ಬ್ರಹ್ಮದೇವನಿಚೆ ಪೂಜಿಸಲ್ಪಡಿದ ಶ್ರೀಮನ್ ಮೂಲರಾಮಚಂದ್ರದೇವರು ಶ್ರೀ ಬ್ರಹ್ಮದೇವರ ಕರಾರ್ಚಿತ ಶ್ರೀಮನ್ ಮೂಲರಾಮಚಂದ್ರ ಮೂರ್ತಿ ತಸ್ಮಾದ್ವಾಯೇ ये तस्मान् मनोमया ಅನ್ಯೋಂತರ ಆತ್ಮ ವಿಜ್ಞಾನಮಯಃ तेनैष पूर्णः ಸವಾಯೇಜ ಪುರುಷವಿಧಯೇ ವಾ तस्य पुरुषविधता ಅನ್ವಯಂ ಪುರುಷವಿದಃ तस्य श्रद्धैव शिरः ಋತಂ ದಕ್ಷಿಣಪಕ್ಷಃ यमुत्तरः पक्षः ಯೋಗ ಆತ್ಮಾ पुच्छम् प्रतिष्ठा ತಪ್ಯೇಜಶ್ಲೋಕೋ ಭವತಿ विज्ञानै यज्ञम् तनुते ಕರ್ಮಾಣಿ ತನುತೇಪಿ ಚ ज्ञानम् देवाः सर्वे ಬ್ರಹ್ಮಜ್ಯೇಷ್ಠಮುಪಾಸತೆ ज्ञानम् ब्रह्म चेद्वेद ಸ್ವಾಚ್ಛೇನ್ನ ಪ್ರಮಾದ್ಯದಿ ಶ್ರೀ ವೇದವ್ಯಾಸದೇವರ ವ್ಯಾಸಮುಷ್ಟಿಗಳು ಶ್ರೀ ವೇದವ್ಯಾಸದೇವರ ವ್ಯಾಸಮುಷ್ಟಿಗಳು शरीरे पाप्मनो हित्वा ಸರ್ವಾನ್ ಕಾಮಾನ್ ಸಮಶ್ನುತ ಇತಿ तस्यैष एव शारीर आत्मा ಯಃ ಪೂರ್ವಸ್ಯ तस्माद्वाये तस्माद्विज्ञानमया ನ್ಯೋಂತರ ಆತ್ಮಾನಂದಮಯಃ तेनैष पूर्णः ಸವಾಯೇಜ ಪುರುಷವಿಧಯೇ ವಾ तस्य पुरुषविधता ಅನ್ವಯಂ ಪುರುಷವಿದಃ तस्य प्रियमेव शिरः ಪಕ್ಷಃ प्रमोदवुत्तरः पक्षः ಆನಂದ ಆತ್ಮಾ ब्रह्मपुच्छम् प्रतिष्ठा ಶ್ಲೋಕೋ ಭವತಿ असन्नेव स भवति ಜಗದ್ಗುರು ಶ್ರೀಮನ್ ಮಧ್ವಾಚಾರ್ಯರಿಗರಾರ್ಚಿತ ದಿಗ್ವಿಜಯ ರಾಮಚಂದ್ರ ದೇವರು ದಶಾವತಾರ ಪೀಠ ಶಿರಪಾದಗಳಲ್ಲಿ ಸುದರ್ಶನ ಜಗದ್ಗುರು ಶ್ರೀಮನ್ మధ్వాచార్యులవారు చే పూజించబడిన దిగ్విజయ రామచంద్ర దేవుడు దశావతార పీఠము శిరపాదలందు సుదర్శనం గలదు జగద్గురు శ్రీమన్ మధ్వాచార్యరికరార్చిత దిగ్విజయ రామచంద్ర దేವರು असन्नेव स भवति असत्ब्रह्मेति वेद चेत् अस्ति ब्रह्मेति चेद्वेद ता
मे नन्ददो विदुरिति तस्यैष एव शारीर आत्मा ಶ್ರೀ ರಾಘವೇಂದ್ರ ಸ್ವಾಮಿಗಳವರಿಂದ ಪೂಜಿತವಾದ ಸಂತಾನ ಗೋಪಾಲಕೃಷ್ಣ ದೇವರು ಸಂತಾನ ಕೃಷ್ಣ ಪ್ರತಿಮಾ ಸುವರ್ಣಿ ಸರ್ವಸಿದ್ಧಿದ ಉಪಾಸ್ಯ ರಾಘವೇಂದ್ರಾರೇಹಿ ಅಘನಾಜನ ಕೀರ್ತಿವಿಹಿ ಶ್ರೀ ರಾಘವೇಂದ್ರ ಸ್ವಾಮಿಗಳವರು ಉಡುಪಿಗೆ ದಿಗ್ವಿಜಯ ಮಾಡಿಸಿದಾಗೆ ಅಲ್ಲಿ ಚಂದ್ರಿಕಾ ಎಂಬ ಗ್ರಂಥಕ್ಕೆ ಪ್ರಕಾಶಂಬ ವ್ಯಾಖ್ಯಾನವನ್ನು ರಚಿಸುವಾಗ ಈ ಸುಳ್ಯದ ಮೃದುವೆಯನ್ನು ತಾವೇ ನಿರ್ಮಾಣ ಮಾಡಿ ಶ್ರೀಕೃಷ್ಣನ ಸನ್ನಿಧಾನದಲ್ಲಿ ಇಟ್ಟು ಪೂಜಿಸಿ ತಗುರುಂಡು ಬರ್ತಕ್ಕಂತಹದ್ದು ಸರ್ವಸಿದ್ಧಿಯನ್ನು ಕೊಡ್ತಕ್ಕಂತಹದ್ದು ಇದೇ ಕೃಷ್ಣನ ಉಪಾಸನಾ ಬಲದಿಂದ ಸನ್ನಿಧಾನದಲ್ಲಿ ಸರ್ವಸಿದ್ಧಿಯಂತ್ರ ಸಂತಾನಯಂತ್ರ ಮತ್ತು ಭೀತಿಯಂತ್ರ ಇವರು ನೋಡ್ತಕ್ಕಂತಹದ್ದು ಪರಂಪರಾ ಪ್ರಾಪ್ತವಾಗಿದೆ. ಯಃ ಪೂರ್ವಸ್ಯ ಅತಾದೋ ವಿದ್ವಾನಮಂ ಲೋಕಂ ಪ್ರೇತ್ಯ ಗಚ್ಚನ ಗಚ್ಚತಿ ಆಹೋ ವಿದ್ವಾನಮಂ ಲೋಕಂ ಪ್ರೇತ್ಯ ಚಿತ್ಸ್ನಮಶ್ನುತ ಸ್ವಗಾಮಯದಾ ಸ್ಯಾಂ ಪ್ರಜಾಯೇಯೇತಿ ಸತಪೋತಪ್ಯದಾ ತಪಸ್ತಪ್ತ್ವಾ ಇದಗಂ ಸರ್ವಮಸೃಜದಾ ಇದಂ ಕಿಂಚ ಸೃಷ್ಟ್ವಾ ದೇವಾನುಪ್ರಾವಿಶತ ಅದನು ಪ್ರವಿಶ್ಯ గజకురవాసు జయతీర్థరకరార్చిత జయరామచంద్ర దేవరు గజకురవాసులు జయతీర్థల వారు చే పూజించబడిన జయరామచంద్ర దేవుడు గజకురవాసు జయతీర్థరకరార్చిత జయరామచంద్రమూర్తి సత్యత్యజ్జాభవత్ నిరుక్తంజా నిరుక్తంజా నిలయనంజ విజ్ఞానంజా విజ్ఞానంజా త్యంజానృతంచ సత్యమభవత్ యదిదం కింజా సత్యమిత్యా చక్షతే తప్పేన శ్లోకో భవతి శ్రీమాన్ విష్ణు ప్రజాతో దశరథనుమదే రామనామాతనీతో విశ్వామిత్రేణ మంత్ర హృదనుజదహితస్తాటకాం గాతగోస్త్రం ఆయన్ రామ సవార్యో ధ్వనిర్భార్గవేశ్వాదరూప హత్వా దగ్ధం సురారిం పురుగవృష్టి నీలాదేవి కరార్చిత శ్రీ భూదుర్గాన్విత వైకుంఠ వాసుదేవరు నీలాదేవి చే పూజించబడిన శ్రీ భూదుర్గాన్విత వైకుంఠ వాసుదేవుడు నీలాదేవి కరార్చిత శ్రీ భూదుర్గాన్విత వైకుంఠ వాసుదేవమూర్తి కైకేయీ ప్రీతిహేదో సదహజనమదో వల్కలీయానరణ్యం గంగాధారీ గృహాచ కృతరుజురజుడో గ్రీష్మదే పుత్రమాన్య ಶ್ರೀ ಸುಬುಧೇಂದ್ರ ತೀರ್ಥರು ಪ್ರಗಾಢರಹಿತ ಚಂದ್ರಿಕಾ ಮಂಗಳ ಮಹೋತ್ಸವದ ಸ್ಮರಣೆಗಾಗಿ ಶ್ರೀ ಸುಬುಧೇಂದ್ರ ತೀರ್ಥರು ಸಂಸ್ಥಾನಕ್ಕೆ ಸಮರ್ಪಿಸಿದಂತಹ ಸುವರ್ಣಮಯವಾದ ಚತುರ್ಭುಜ ವೇಣುಗೋಪಾಲಕೃಷ್ಣ ದೇವರು ದತ್ವಾಸ್ಮೈ ಬಾದುಗೆ ಸ್ವೇ ಕ್ಷಿತಿವನೃತೋ ವೇತನಂ ಗಾಕನೇತ್ರಂ ಯಸ್ಯಾರಾಧೋಜನಾಂ ನಾಮನಮದರ್ವಿದೋ ದಂಡಕಂ ದಾವದೇಷ್ಣಂ